राजाय नमः दीपमलङ्कृत्य स्वयमलङ्कृत्य भोभो दीपनमस्तुभ्यमात्मज्योतिप्रकाशकः यावत् पूजां अक्षन्तल यावत् पूजां समाप्तस्य तावत् त्वं सुस्थिरा भव। नमस्कार। दीपराजाय नमः दीपमलङ्कृत्य स्वयमलङ्कृत्य కంకణాలు కట్టారు. प्रियमेधासो अर्चत अर्चन्तपुत्रका उत पुरन्न दृष्टुवर्षद अर्चत प्रार्चत हरि ओं तत्संजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पते ओं शान्तिः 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 तत्संजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पते ओं शान्तिः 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 सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपात् तच्छंजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ओं शान्तिः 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 सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्छभव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानश्च
महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतु शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातोऽच्चरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मश्चरद्दविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन्नो पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यारुषश्चे तस्माज्जज्ञात् सर्वतः रुचः सामाग्यज्ञिरे छन्दागुंसि जज्ञिरे तस्मादो यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयादतः गावो जज्ञिरे तस्मादो तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कतिदाव्यकल्पयन् मुखं किमस्य गो बाहू काभूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैष्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम्म कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वापि वदन् यदास्ते धाता पुरस्ताद्यमुदा जहर शक्रप्रविद्वान् प्रतिशतसहस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनेन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रीक्षते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषान अमुं मनिषान सर्वं मनिषान तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु न किन् दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तुपदे शञ्चतुष्पदे सम्राजञ्च श्रियमेवावरुन्धे शीते वाते पुण्यजेत्याः क्षेमो वै राष्ट्रस्य क्षेमो वै राष्ट्रस्य शीतो वातः क्षेमेवावरुन्धे చూశాను దూరం చేస్తాను మీరు వెళ్ళండి అనంత ఆగా వస్తుంది हरि ओं शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओं शान्तिः शान्तिः शान्तिः
तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पते सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपात् सभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धोदयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं विक्रामतु शासनानशने अभि तस्माद्विराट जायत विराजो अधिपूरुषः स जातोऽच्चरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मश्चरद्दविः सप्तास्यासन् परिरयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञन्तनुवानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्गिषि प्रौक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यारुषश्चये तस्माज्जज्ञात् सरोतः रुचः सामानि जज्ञिरे चन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं विदधुः कतिदाव्यकल्पयन् मुखं किमस्य को बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जौत्समवर्तता पद्भ्यां भूमिर्दिशस्तोत्र आतु तथा लोकागुमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् परिषत्सदस्रः तमेवं विद्वान् अमृतैव भवति नान्यपन्था विद्यते नाय प्रजापतिश्च निर्गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति विरथा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणे जनयन्तः देव अग्रे तदब्रुवन् यस्त्वं ब्राह्मणो विद्यात् तस्य देवा असंवशे दीक्षते लक्ष्मी च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः Sukumar Writings Sukumar Writings and Bannivasa Works. Idupu Kaitam. All the best. Make 100 scores. All the best, all the best, all the best. Nalguru. Also, theatrical another Chepana. అవన్నీ బయట బయట వచ్చారా క్లాప్స్ బయటకు వస్తే బయట
ఏ Sariri papa pada dasa sanida papa sariri papa pada dasa sanida papa dasa sa sa dasa sa sa dasa sa ri sa da ni da dasa sa sa dasa sa sa dasa sa ri sa da ni da ga ri sa sa ri ri papa ga ri sa sa ri ri pa Sariri papa pada dasa sanida papa sariri papa pada dasa sanida papa dasa sa sa dasa sa sa dasa sa ri sa da ni da dasa sa sa dasa sa sa dasa sa ri sa da ni da ga ri sa sa ri ri papa ga ri sa sa ri ri pa
దస సని ద ప దస స స దస స స దస సారి సదని ద దస స స దస స స దస సారి సదని ద గరి స గరి స సారి రి ప గరి స గరి స గరి స సారి రి ప tom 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 taranana tom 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 taranana tom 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 taranana tom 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 taranana tom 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 taranana tom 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 taranana tom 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 టైటిల్ లాంచ్ ఇదైనా ఓపెన్ కొట్టు అవునా ఓపెన్ కదా కొట్టవచ్చు లైవ్ స్టార్ట్ అమ్మా కాదు బటన్ చిన్న డౌట్ ఉంది ఇది కాదు బటన్ I'll say it and I'll announce it. ఫస్ట్ కంటెంట్ తీసేసి మీరు అనౌన్సర్స్ పెట్టండి లాంచ్ అని చెప్పండి అక్కడ ఆటోమేటిక్గా వెనకాల నుంచి డ్రాప్ చేయండి Morning, everyone, and all the best to the entire team. This is the launch. సరిరి పప పద దస సని ద ప సరిరి పప పద దస సని ద ప దస స స దస స స దస సారి సదని ద దస స స దస స స దస సారి సదని ద గరి స గరి స సారి రి ప గరి స గరి స గరి స సారి రి ప tom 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 taranana tom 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 taranana tom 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 taranana tom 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 tom
పద దస సని ద ప సరి రి ప ప సరి రి ప ప పద దస సని ద ప దస స స దస స స దస స రి స ద ని ద దస స స దస స స దస స రి స ద ని ద గరి స గరి స స రి రి ప ప గరి స గరి స గరి స స రి రి ప. మణి స్టేజ్ మీదకి రా. Dum
పదాద పమగరి సరిరి పప పదద సనిదా పాప సరిరి పప పదద సనిదా పాప దస స దస సారి సదని దస స దస సారి సదని గరి స సారి రి పాప గరి స సారి రి పా సరిరి పప పదద సనిదా పాప సరిరి పప పదద సనిదా పాప దస స దస సారి సదని దస స దస సారి సదని గరి స సారి రి పాప గరి స సారి రి పా పదాద పమగరి సరిరి పప పదద సనిదా పాప సరిరి పప పదద సనిదా పాప దస స దస సారి సదని దస స దస సారి సదని